नमस्ते प्रिय प्रेक्षकाः सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। केरळराज्यवत् तमिळ्नाड् पश्चिमबङ्गाल् असम राज्येषु पोण्डिचेरी केन्द्रशासनप्रदेशे च विधानसभानिर्वाचने सञ्जातेषु फलेषु इतराणि दलानि व्यक्तं भूरिपक्षं लभ्यमानः सन् वर्तन्ते। केरळराज्ये UDF संघः बृहत् विजयपथम् आरोहति स्म। तमिळ्नाडु राज्ये प्रथम मत्सरार्थी इति रूपेण रङ्गे आगतः TVK दल अध्यक्षः सिनेमा चलच्चित्रतारं च श्री विजय महोदयः अप्रतीक्षितं विजयपथम् आरुरोह। पश्चिमबङ्गाल् राज्ये वर्षाणि यावत् ममता बानर्जी महोदयायाः तृणमूल कांग्रेस दलं विरुद्ध्य भाजपा संघः विजयपथम् आरोहति स्म। केन्द्रशासनप्रदेशे पोण्डिचेरी राज्ये NDA संघः सुव्यक्तं विजयम् अलभत। अभिनन्दनानि। अमेरिकन् राष्ट्रस्य नाविक उपरोधं विरुद्ध्य इरान् राष्ट्रं स्वस्य हॉर्मुस् जलमार्गद्वारा 10,00,000 बारल् तैलं निर्यातं करोतीति ज्ञायते। मा किं 40 कोटि $, 46 लक्षं बारल् तैलं निर्यातमिति साटेलैट् विवरणानि साक्षीकरोति। हॉर्मुस् जलमार्गस्य उत्तरकूले इरान् राष्ट्रस्य भूमिशास्त्रपरा विशेषता ईदृश तैलनिर्यातविषये सहायकरम् आचरतीति ज्ञायते। धन्यवादः।